गणनायकाय गणदैवताय गणाध्यक्षाय धीमहि गुणशरीराय गुणमण्डिताय गुणेशानाय धीमहि गुणातीताय गुणाधीशाय गुणप्रविष्टाय धीमहि एकदन्ताय वक्रतुण्डाय गौरीतनयाय धीमहि गजेशानाय भालचन्द्राय श्रीगणेशाय धीमहि एकदन्ताय वक्रतुण्डाय गौरीतनयाय धीमहि गजेशानाय भालचन्द्राय श्रीगणेशाय धीमहि। श्रीरुद्राध्यायः हरः ॐ। अस्य श्रीरुद्रस्य प्रश्नश्चानष्टमचन्दः अघोरऋषिः सङ्कर्षणमूर्तिस्वरूपो योऽसावादित्यः परमपुरुषस्य एष रुद्रो देवता अग्निक्रतुचरमायमिस्तकायगम् एकादश रुद्रीये जपाभिषेके विनियोगः सकलस्य श्रीरुद्राध्यायश्च श्रीरुद्रो देवता एका गायत्री छन्दः तिस्रो नष्टो पस्तिस्रः प्रज्ञस्य तानुष्टुभोद्गौ जगत्तौ परमेश्वर ऋषिः श्री उमा महेश्वर प्रसाद सिद्ध्यर्थे जपाभिषेके विनियोगः नमः शम्भवे च अग्निहोत्रात्मने अंगुष्ठाभ्यां नमः मयो भवे च दर्श पूर्णमासात्मने तर्जनीभ्यां नमः नमः शङ्कराय च चातुर्मासात्मने मद्दवाभ्यां नमः महेश्वराय च निरूढपशुबन्धात्मने अनामिकाभ्यां नमः नमः शिवाय च ज्योतिष्ठोमात्मने कनिष्ठिकाभ्यां नमः शिवतराय च सर्वकृत्वात्मने करतलकरप्रस्थाभ्यां नमः नमः शम्भवे च अग्निहोत्रात्मने हृदयाय नमः मयो भवे च दर्श पूर्णमासात्मने शिरसि स्वाहा नमः शङ्कराय च चातुर्मासात्मने शिखाय वौषट् महेश्वराय च निरुडुपशुबन्धात्मने कवचाय नमः शिवाय च ज्योतिष्ठोमात्मने नेत्रत्रयाय वौषट् शिवतराय च सर्वकृत्वात्मने अस्त्राय फट् ॐ भूर्भुवस्वः रोमिति दिग्बन्धः अथ ध्यानम्
अदरादिसमस्तचक्रनीचये यो हंसरूपः शिवो नित्यानन्दगुरुप्रसादविभवब्धवादिसंज्ञोऽभवत् अचरादिविवेदतः पुनरौसौ षड्लिङ्गरूपो भवत् तस्मै श्रीगुरुमूर्तये गिरिसूता भर्त्रे नमस्कुर्महे आपाताडनवस्तलान्तभुवनब्रह्माण्डमाविष्कुर ज्योतिष्पाटिकलिङ्गमौलिविलसत्पूर्णेन्दुवान्ताम्रतै अस्तोकाप्लुतमेकवारमनिशम् रुद्रानुवाकं जपन् ध्यायेदीप्सितसिद्धये ध्रुवपदम् विप्रोऽभिषिञ्चेच्छिवम् ब्रह्माण्डव्याप्तदेहावसित हिमरुचावासमानाभुजङ्गैः कण्ठे कालाः कपार्दाकलितशशिखलाचण्ड कोदण्डहस्ताः रक्षारुद्राक्षभूषा सुललित विभवा शाम्भवा मूर्तिभेदा रुद्राः श्रीरुद्रसूक्तप्रकटितविभवानः प्रयच्छन्तु सौख्यम् ॐ नमोऽहम् पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने शुद्धस्फटिकसङ्काशम् शुद्धविद्याप्रदायकम् शुद्धं पूर्णचिदानन्दम् सदाशिवमहं भजे श्रीरुद्रप्रश्नः पञ्चमः प्रपाठकः श्रीगुरुभ्यो नमः हरिः ओम् ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यवउतोतैषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुतते नमः या तैषु शिवतमा शिवं बभूवते दनुः शिवाशरव्या या तव तया नो रुद्रमृडया या ते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तनुवाशन्तमया गिरिशन्ताभिचाकशीः यामिषं गिरिशन्तहस्ते बिभर्षस्तवे शिवां गिरित्रतां कुरु माहिगंसीः पुरुषं जगत् शिवेन वचसा त्वा गिरिशाच्छावदामसि यथा नः सर्वमिज्जगदयक्ष्मकं सुमना असत् अद्य वोचदधिवक्ताः प्रथमो दैव्योऽभिषक् ऐगश्च सर्वाङ्घ्यम्बयन् सर्वाश्च यातु धान्यः असो यस्ताम्रो अरुणवुत बभृश्वमङ्गलः ईचे मागं रुद्राभितो दिक्षु श्रिता सहस्रशो अवैशागं हेड ईमहे असौ यो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपा दृशन्न दृशन्नुदहार्यः
उतैनं विश्वाभूतानि च दृष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय ईडुसे अतो ये अस्य सत्त्वानोऽहं तेभ्यो करं नमः प्रमुञ्च धन्वनत्वमुभयोरार्त्नियोर्जाम् याश्च ते हस्तैषवः पराता भगवो वपा अवतत्यधनुस्त्वगं सहस्राक्षशतेषु दे निशीर्य शल्यानां मुखा शिवो नः सुमना भव विज्जं धनुः कपर्दिनो विशल्यो बाणवागम्बुत अनेशन्नाशेषवाबुरश्च निषङ्गतिः याते हेतिर्मेडुष्टमहस्ते बभूव ते धनुः तयास्मान् विश्वतस्मव यक्ष्मया परिभुज नमस्ते अस्वायुधाय नातताय दृष्टवे उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् ऋणक्त विश्वतः अथो ये सुदिस्तवारे अस्मन्निदेहितम् शम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय सर्वेश्वराय सदाशिवाय शङ्कराय मृत्युञ्जयाय श्रीमन्महादेवाय नमः नमो हिरण्यबाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय त्रिशीमते पतीनां पतये नमो नमो बभ्लुषाय विव्याधिने अन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवश्चयेत्यै जगतां पतये नमो नमो रुद्राय तताविने क्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमो रोहितायस्तपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृतायौषधीनां पतये नमो नमः उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृत्स्नवीताय धावते सत्त्वनां पतये नमः नमः सहमानाय निर्व्याधिना व्याधिदीनां पतये नमो नमः ककुबाय निषङ्गिणे सेनानां पतये नमो नमो निषङ्गिणैषु धिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः त्रिकाविभ्यो जिगागं सद्भ्यो मुष्णतां पतये नमो नमो अशिमद्भ्यो नक्तं चरद्भ्यः प्रक्रन्तानां पतये नमो नमः उष्णीशिने गिरिचराय कुलञ्चानां पतये नमो नमः इषुमद्भ्यो धन्वाविभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयुच्छद्भ्यो विसृजभ्यश्च वो नमो नमो अशद्भ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमो
नमः सभाभ्य सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः नमः आव्यादिनीभ्यो विविद्यन्तीभ्यश्च वो नमो नमः उगुणाभ्यस्त्रगं हतीभ्यश्च वो नमो नमो ग्रत्सेभ्यो ग्रत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यः संग्रहीतृभ्यश्च वो नमो नमः तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः इषुकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमः मृगयभ्यश्वनिभ्यश्च वो नमो नमः अश्वभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च क्षिपिविष्टाय च नमो मेढुष्टमाय चेषुमते च नमो रस्वाय च वामनाय च नमो बृहते च वरसीयसे च नमो वृद्धाय च संवृध्वने च नमो अग्र्याय च प्रथमाय च नमः आशवे च जिराय च नमः शीघ्रियाय च शीभ्याय च नमः ऊर्म्याय च वस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापगल्भाय च नमो जगन्याय च बुद्धियाय च नमः सौभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय चावसान्याय च नमो वन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय चाशुरथाय च नमः शूराय चावभिन्दते च नमो वर्मिणे च वरोधिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो द्रष्टवे च पम्रशाय च नमो धूताय च प्रहिताय च नमो निषङ्गिणे चेषु धिमते च नमः तीक्ष्णे शवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पत्याय च नमः काट्याय च नीप्याय च नमः शूद्याय च सरस्याय च नमो नाध्याय च वैशन्त्याय च नमः कूप्याय च वट्याय च नमो वर्षाय च वर्षाय च नमो मेघ्याय च विद्युत्याय च नमः ईद्रियाय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः
शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः तीर्थाय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च लाध्याय च नमः सस्याय च फेन्याय च नमः सिकत्याय च प्रवाह्याय च नम इरिण्याय च प्रपत्याय च नमः किगिंशिलाय च क्षयणाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठाय च ग्रह्याय च नमस्तल्प्याय च गेह्याय च नमः काट्याय च गौवरेष्ठाय च नमो हृदयाय च निवेष्टाय च नमः पागं सव्याय च रजस्याय च नमः शुष्काय च हरित्याय च नमो लोप्याय चोलप्याय च नमो ऊर्व्याय च सूर्म्याय च नमः पर्ण्याय च पर्णसद्याय च नमोपगुरमाणाय चापिग्धते च नमाख्यद्धते च प्रख्यद्धते च नमो वः किरिकेभ्यो देवानागम् हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नमः आनिर्हतेभ्यो नमामि वत्केभ्यः द्रापे अन्धसस्पते दरिद्रन्नीललोहिता ईशां पुरुषाणामेषां पशूनां माभेर्मा रोमो ईशां किं च नाममत् या ते रुद्रशिवा तनो शिवा विश्वाह वेशजी शिवा रुद्रस्य वेशजी तया नो मृड जीवसे हिमागं रुद्राय तवसे कपर्दिने क्षयद्वीराय प्रभुरामहे मतिम् यथा नश्यमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् व्रडानो रुद्रोतनो मयस्क्रदि क्षयद्वीराय नमसा विधेमते यच्छं च योश्च मनुराय जे पिता ददश्याम तव रुद्रप्रणीतो मानो महन्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितम् मानो वदेष्पितरं मोत मातरं प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोकेतनये मान आयुषि मानो गोषु मानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितो वदीर्हविष्मन्तो नमसा विधेमते आरात्ते गोग्न उत पूरुषग्ने क्षयद्वीराय सुम्नमस्मेते अस्तु रक्षा च नो अधि च देव ब्रूयदा च नः शर्म यच्छद्विवर आह सुयिश्रुतं गर्तसदं विवानं मृगं न भीममुपहत्वमुग्रम् मृडाचरित्रे रुद्रस्तवानो अन्यं ते अस्मन्निवपन्तु सेनाः परिणो रुद्रस्य हेतर्वणक्तो परित्वेषस्य दुर्मतिरगायोः अवस्थिरामगव्यद्भ्यस्तनुष्व
मेड्वस्तोकाय तनयाय मृडया मेडुस्तम शिवतम शिवो नः सुमना भवा परमे वृक्षायुधम् निदाय कृत्यम् वसानाचर पिनाकम् बिभ्रदागहि विकिरिद विलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगम् हेतयोऽन्यमस्मन्निवपन्तु ताः सहस्राणि सहस्रदा बाहुओस्तव हेतयः तासामीशानो भगवः पराचेनामुखप्रदी सहस्राणि सहस्रशो ये रुद्रा अधिभूम्याम् तेषागम् सहस्रयोजने वधन्मानि तन्मसि अस्मिन्नहत्तर्णवे एन्तरिक्षे भवादि नीलग्रीवाशितिकण्ठाः शर्वा अधः क्षमाचराः नीलग्रीवाः शितिकण्ठादिवगम् रुद्रा उपसृताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखाशक्कपर्दिनः ये अन्येषु विविध्यन्ति पात्रेषु पिबतु जनान् ये पताम् पतिरक्षय ऐलभृदा यज्ञदः ये तीर्थानि प्रचरन्ति सृकावन्तानि शङ्गिणः य एतावन्तश्च भूयागंसश्च दिशो रुद्रावितस्थिरे तेषागम् सहस्रयोजनेव धन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्याम् ये एन्तरिक्षे ये दिवि येषामन्नम् वातो वरुषमिषवस्तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदिचीर्दशोर्ध्वास्तेभ्यो नमस्ते नो मृडयन्तु तेयम् विष्णो यश्च नो वेष्टितम्बो जम्भे ददामि चमकप्रश्नः ॐ अग्ना विष्णो सजोषसेमा वर्धन्तु वाङ्गिरः दुम्नैर्वाजेभिरागतम् वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसितिश्च मे दीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुवश्च मे प्राणश्च मे पानश्च मे ज्ञानश्च मे सुश्च मे चित्तम् च मादीतम् च मे वाक् मे मनश्च मे चक्षुश्च मे श्रोत्रम् च मे दक्षश्च मे बलम् च मोजश्च मे सहश्च मायुश्च मे जरा च मात्मा च मे तनूश्च मे शर्म च मे वर्म च मेऽङ्गानि च मे स्थानि च मे परोगंसु च मे शरीराणि च मे जैस्तम् च माधिपत्यम् च मे मन्नुश्च मे भामश्च मे मश्च मेऽम्भश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वर्ष्मा च मे द्राघुया च मे वृद्धम् च मे वृद्धिश्च मे सत्यम् च मे श्रद्धा च मे जगच्च मे धनम् च मे वसश्च मे कृषिश्च मे क्रीडा च मे मोदश्च मे ज्ञातम् च मे जनिष्यमाणम् च मे सूक्तम् च मे सुकृतम् च मे
वित्तं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सुगं च मे सुपतं च मरुद्धं च मरुद्दिश्च मे क्लप्तं च मे क्लप्तिश्च मे मतिश्च मे सुमतिश्च मे शं च मे मयश्च मे प्रियं च मे नु कामश्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वश्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च मे सूश्च मे रसूश्च मे क्षीरं च मे लयश्च मरुतं च मे व्रतं च मे यक्ष्मं च मे नामयच्च मे जीवातुश्च मे दीर्घायुत्तं च मे न मित्रं च मे भयं च मे सुगं च मे